नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते नमस्ते गरुडारूढे डोलासुरभयङ्करी सर्वपाप हरे देवी महालक्ष्मी नमोऽस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तु ते सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिनी मन्त्रमुक्ते सदा देवी महालक्ष्मी नमोऽस्तु ते आद्यन्तरहिते देवी आदिशक्तिमहेश्वरी गज्ञे योगसम्भूते महालक्ष्मीनमोऽस्तु ते स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे सर्वपापहरे देवि महालक्ष्मीनमोऽस्तु ते पद्मासनस्थिते देवी, देवी परब्रह्मस्वरूपिणी परमेशि जगन्मातः महालक्ष्मीनमोऽस्तु ते श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत्सिते जगन्मातः महालक्ष्मीनमोऽस्तु ते, ते महालक्ष्मश्च कस्तोत्रं यः पठेद्भक्तिमान्नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठे नित्यं महापापविनाशनम् द्विकालं यः पठेल् नित्यं धनधान्यसमन्वितः त्रिकालं यः पठेल् नित्यं महाशत्रुविनाशनम् महालक्ष्मीर्भवेन्नित्यं प्रसन्ना वरदाशुभा मकर प्रसन्न भदना सौ तो भाग्यद हस्ताभ्याम् अभयप्रदां मणिगणैर्नानाविधैर्भूषिता भक्ताभिसफलप्रदां हरिहरब्रह्मादिभिः सेवितां पार्श्वे पङ्कजशङ्खपद्मनिभिः युक्तां सदा शक्तिभिः सरसी जल सरोजस्ते भवन तंशुकंधमशोभे तो भगवती हरिवल्लभे मनोजे त्रिभुवन करे प्रतीज मह्यम प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धाम् विभूतिं सुरभिं नमामि परमात्मिकां वाचं पद्मालयां पद्मां श्रुतिं स्वाहां सुधां, सुधां सुधां धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टाम् भवरीम् अदितिं त्यदितिं दीप्तां वसुधां वसुधारिणीं नमामि कमलां कासा कामाक्षी क्रोधसम्भवा अनुग्रहपरां बुद्धिम् अनखां हरिवल्लभा अजोका अमृता लीपता विनाशिनी नमा धर्मन करूंगा लोकमातर पद्म्रििया पद्मस्ता पद्मा पद्मुंदरी पद्मोद्भवा पद्मी पद्मनाभ प्रिया पद्ममाला धरामे पद्मिनी पद्मगन्धिप्रसन्ना प्रसादाभिमुखी प्रभा रमाणि चन्द्रमणना चन्द्रा चन्द्री चतुर्भुजा चन्द्ररूपा इन्दिराम इन्दु आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं पुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमायां वरां श्रियं भास्करीं बिल्बनिलयां परारोहां यशसि वसुन्धरामुदाराङ्गा हरिं देव मारीं धन सिद्धिं जयसूम्यां शुभप्रदां दुर्बलेष्मगतानन्दां वरलक्ष्मीं वसुप्रदां शुभारा हिरण्यप्राकारां समुद्रतनयां जयाम् नमा मंगला देवी, देवी विष्णु विष्णुपक्षस्थलस्थि विष्णुपत्नी सश्रिता दारिद्र्यंसी ते वारिणी नव दुर्गा महाकानीष्णुशिवात्म काल ज्ञान सं भुवनेश्वरीं क्षीरसमुद्रराज कनयां श्रीरङ्गधारेश्वरी जातीभूत समस्तदेव वनितां लोकैकदीपाङ्कुरां श्रीमन्मन्द कटाक्ष लब्धवि भव ब्रह्मेन्द्र गङ्गाधरा स्वां त्रैलोक्यकुटुम्बिनी तरसि जा वन्दे मुकुन्द मातन् नमामि कमले कमलायताक्षी श्रीविष्णुभि कमलवासि निरीक्ष माता क्षीरोदय कमल कोमल गर्भदूरि लक्षी कदी करदं मात्रे नमः हस्ताभ्याम् अभयप्रदां मणिगणैर्नानाविधैर्भूषिता भक्ताभिः फलप्रदां

प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिका वाचं पद्मालयां पद्मां शुचिं स्वाहां सुधां सुधां, सुधां। धन्यां हिरण्मयीं लक्ष्मीं नित्यपुस्तां विभावरी अदितिं त्यदितिं दीप्तां वसुधां, वसुधां वसुधारिणीं नमामि कमलां कातां कामाक्षी क्रोधसंभवा अनुग्रहपरां बुद्धिम् अनघां हरिवल्लभा अशोकामृतां नीताम् लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरामे पद्मिनी गन्धिनीप्रसन्ना प्रसादाभिमुखी प्रभा चन्द्रव चन्द्रा चन्द्री चतु भुजां चन्द्ररूपा इन्दिराम इन्दु सीतराम

ेवमारिणीं धनधान्यकरीं सिद्धिं त्रयशुभप्रदां नृपदेष्म गतानन्दां वरलक्ष्मीं वसुप्रदां शुभारां हिरण्यप्राकारां समुद्रतनयां जयां नमामि मङ्गलां देवीं विष्णुवक्षस्थलस्थिताम् विष्णुपत्नीं सुदुर्नाक्षीं नारायणसमाश्रितां दारिद्रध्वंसिनीं तेणी सर्वोपद्रववारिणीं नवदुर्गां महाकालीं ब्रह्मविष्णुशिवात्मिकां श्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरी गङ्गधारेश्वरी जातीभूतसमस्तदेव वनितां लोकैकदीपाङ्कुरा श्रीमन्मन्दकटाक्षलब्धवि भव ब्रह्मेन्द्र गङ्गाधरा स्वां त्रैलोक्यकुटुम्बिनी तरसि जा वन्दे मुकुन्द प्रिया मातन्नमामि कमले कमलाय चाक्षी श्रीविष्णुभिनवासिनिमाता क्षीरोदेव कमल कोमल गर्भगौरीय श्रीप्रदीद भरदौनवतां शरण् श्री श्री नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते शंखचक्रपदा महालक्ष्मी नमोस्तुते ते नमस्ते गरुडारूढ़े दोलासुर भयंकरी सर्वपाप हरे महालक्ष्मी नमोस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवि महालक्ष्मी नमोऽस्तु ते दे। सिद्धिबुद्धिप्रदे देवि भुक्ति भुक्तिमुक्तिप्रदायिनी मन्त्रमुक्ते सदा देवि महालक्ष्मी नमोऽस्तु ते आद्यन्तरहिते देवी आदिशक्ति आदिशक्तिमहेश्वरी योगज्ञे योगसम्भूते महालक्ष्मीनमोऽस्तु ते स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे सर्वपापहरे देवी महालक्ष्मी नमोऽस्तु ते पद्मासनस्थिते देवी देवि परब्रह्मस्वरूपिणी परमेसि जगन्मातः महालक्ष्मी नमोऽस्तु ते श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत्सिते जगन्मातः